గోవింద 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 दुर्गाणि विश्वा पूश्च पृथ्वी बहुला न कुर्वी भवतोकायतनयाय शय्यो प्रकारवो मननावक्ष्यमानाः देवद्रीचीन्नयथ देवयन्तः दक्षिणावाग्वाजिनी प्राच्येति हविर्भरन्त्यग्नये घृताची इन्द्रन्नरो युजे रथम् जगृह्णाते दक्षिणमिन्द्रहस्तम् वसूयवो वसुपते वसूनाम् विद्माहित्वा गोपतिगुंशूरगोनाम् अस्मभ्यं चित्रं वृषणगुंरयिन्दाः तदेदं विश्वमभितः पशव्यम् यत्पश्यसि चक्षुषा सूर्यस्य गवामसि गोपतिरेक इन्द्र भक्षीमहिते प्रयतस्यवस्वः समिन्द्रणो मनसा नेषि गोभिः सगुंसूरिभिर्मघवन् स्वस्त्या संब्रह्मणा देवकृतं यदस्ति सन्देवानागुंसुमत्या यज्ञियानाम् आराच्छत्रुमपबाधस्व दूरम् उग्रो यः शम्भः पुरुहूततेन अस्मे देहि यवमद्गोमदिन्द्र गृहीदियञ्जरित्रे वाजरत्नाम् आवेधसगुंसहि शुचिः बृहस्पतिः प्रथमं जायमानः महो ज्योतिषः परमे व्योमन् सप्तास्यस्तु विजातो रवेण विसप्तरश्मिरथमत्तमागुंसि बृहस्पतिः समजयद्वसूनि महो व्रजान् गोमतो देव एषः अपस्यशासन् सुबलप्रदीप्तः बृहस्पतिरुहन्त्यमित्रमर्कैः बृहस्पते पर्येवा पित्रे आनो दिवः पावीरवी इमा जुह्वानायस्ते स्तनः सरस्वत्यभिनो नेषि इयगुंसुष्मेभिर्भिसखायुवारुजतु स्वानुगिरीणान्तविषेभिरूर्मिभिः पारावदग्नीमवसे सुवृत्तिभिः सरस्वतीमा विवासे मधीतिभिः
माशुम् सोमो वीरं कर्मण्यं ददातु साधन्यं विदध्यगो सभेयम् पितुश्रवणय्यो ददाश तस्मै आषाढयुत्सु सोमक्रतुभिः या ते धामानि हविषा यजन्ति त्वमिमा ओषधीः सोमविश्वाः त्वमपो अजनयस्त्वङ्गाः त्वमाततन्थोर्वन्तरिक्षम् त्वं ज्योतिषावितमोऽवर्था या ते धामानि दिवि या पृथिव्याम् या पर्वतेष्वोषधीष्वप्सु तेभिर्नो विश्वैः सुमना अहेडन् राजन् सोमप्रतिहव्यागृभाय विष्णोर्नुकन्तदस्य प्रियम् प्रतद्विष्णुः परो मात्रया तनुवावृधाना न ते महित्वमन्वश्नुवन्ति उभे ते विद्मरजसि पृथिव्या विष्णो देवत्वम् परमस्य वित्से विचक्रमे त्रिर्देवः आते महो यो जात एव अभिगोत्राणि आभिस्पृधो मिथतिररिषण्यन् अमित्रस्य व्यथया मन्युमिन्द्र आभिर्विश्वा अभियुजो विशूचिः आर्याय विशोवतारीर्दासीः अयगोषण्वे अथ जयन्नुतघ्रन् अयमुत प्रकृणुते युधागाः यदा सत्यं कृणुते मन्युमिन्द्रः विश्वं दृढं भयत एतदस्मात् अनस्वधामक्षरन्नापो अस्य अवर्धतमध्यानाव्यानाम् सध्रीचीनेन मनसा तमिन्द्र ओदिष्ठेन हन्वना हन्नभिद्योन् मरुत्वन्तं वृषभं वावृधानम् अकारिन्दिव्यगुंशासमिन्द्रम् विश्वासाहमवसे नूतनाय उग्रगुंसहोदामिहतगुंहुवेम जनिष्ठा उग्रः सहसेतुराय मन्द्र ओजिष्ठो बहुलाभिमानः अवर्धनमिन्द्रम् मरुतश्चिदत्र माता यद्वीरम् दधनद्धनिष्ठा क्व स्यावो मरुतः स्वधासीत् यन्मामेकगुंसमधत्ता हि हत्ये महद्गुह्युग्रस्तविषस्तु विश्वान् विश्वस्य शत्रोरणमम्बधस्मै वृत्रस्य त्वाश्वशथाधीशमाणाः विश्वे देवा अजहुर्ये सखायः मरुद्भिरिन्द्र सख्यन्ते अस्तु अथेमा विश्वाः पृतना जयासि
मरुत इन्द्रियेण स्वेन भामेन तविशो बभूवान् अहमेतामनवे विश्वश्चन्द्राः सुगावश्चकरवज्रबाहुः स यो वृषा वृष्ण्येभिः समोकाः महोदिवः पृथिव्याश्च सम्राट् सतेन सत्त्वा हव्यो भरेषु मरुत्वान्नो भवत्विन्द्रहूती इन्द्रो वृत्रमतरद्वृत्रतूर्ये अनाधृष्यो मघवाशूर इन्द्रः अन्वेनं विशो अवदन्तपूर्वीः अयगो राजा जगतश्चरुषणीनाम् स एव वीरः स वीर्यावान् स एकराजो जगतः परस्पाः यदा वृत्रमतरच्छूर इन्द्रः अथा भवद्दभिताभिक्रतूनाम् इन्द्रो यज्ञं वर्धयन् विश्ववेदाः पुरोडाशस्य जुषतागो हविर्नः वृत्रन्तीर्त्वा दानवं वज्रबाहुः दिशो दृगुंहनेन इमं यज्ञं वर्धयन् विश्ववेदाः पुरोडाशं प्रतिगृह्णात्विन्द्रः यदा वृत्रमतरच्छूर इन्द्रः अथैकराजो अभवज्जनानाम् इन्द्रो देवाञ्छम्बरहत्य आवतु इन्द्रो देवानामभवत्पुरोगाः इन्द्रो यज्ञे हविषा वावृधानः वृत्रतोर्नो अभयगो शर्म यगोसत् यः सप्त सिन्धो गोरदधात् पृथिव्याम् यः सप्त लोकान् गृह्णोद्दिशश्च इन्द्रो हविष्मान् सगणो मरुद्भिः वृत्रतूर्नो यज्ञमिहोपयासत् इन्द्रस्तरस्वानभिमातिहोग्रः हिरण्यवाशीर्षिरः सुवर्षाः तस्य भयगो सुमतौ यज्ञियस्य अपि भद्रे सौमनसे स्याम हिरण्यवर्णो अभयं कृणोतु अभिमातिहेन्द्रः पृतनासु जिष्णुः स नः शर्म त्रिवरोधं वियगुंसतु योऽयं पात स्वस्तिभिः सदा नः इन्द्रगुस्तु हि वज्रिणगुस्तोमपृष्ठम् पुरोडाशस्य दुषतागो हविर्नः हत्वाभिमातेः पृतनाः सहस्वान् अथा भयं गृह्णहि विश्वतो नः स्तुहि शूरं वज्रिणमप्रदीप्तम् अभिमातिहनं पुरुहूतमिन्द्रम् य एक इच्छतपतिर्जनेषु तस्मादिन्द्राय हविराजुहोत इन्द्रो देवानामधिपाः पुरोहितः दिशां पतिरभवद्वादिनीवान् अभिमातिहानमिषस्तु विश्वान् अस्मभ्यं चित्रं वृषणगोरयिन्दाः यदिमे द्यावा पृथिवी महित्वा बलेनाद्रुगुंहदभिमातिहेन्द्रः स नो हविः
तस्य नु वीर्याण्यहन्नहिम् इन्द्रो यातोमसि तस्य राजा शमस्य त शृङ्गिणो वज्रबाहुः सेतुराजा क्षेति चलुषणीनाम् अरान्ननेमिः परिता बभूव अभिसिद्ध्वो अधिगादस्य शत्रून् विदिग्मेन वृषभेण पुरोभेत् संवज्रेण सृजद्वृत्रमिन्द्रः प्रस्वाम् मतिमतिरच्छाशदानः विष्णुम् देवम् वरुणमूतये भगम् मेधसा देवावपयाय जध्वम् तानो यज्ञमागतम् विश्वधेना प्रजावदस्मे द्रविणेह दत्तम् मेधसा देवावपयाय जध्वम् विष्णुम् च देवम् वरुणम् च रातिम् तानो अनीवा अपबाधमानौ इमं यज्ञम् जुषमाणामुपेतम् विष्णो वरुणायुवमध्वराय नः विषेजनाय महिषर्म यच्छतम् दीर्घप्रयुज्युः हविषा वृधानः ज्योतिषाराधीर्दः तन्तमागुंसि ययो रोजसास्कभिता रजागुंसि वीर्येभिर्वीरतमाशविष्ठा यापत्येते अप्रतीत्ता सहोभिः विष्णो अगन्वरुणा पूर्वहूतौ विष्णो वरुणामभिषस्ति पावा देवाय जन्त हविषा घृतेन अपामैवागुंसे धतगो रक्षसश्च अथा दत्तं यजमानाय श्रियोः अगोहोमुचा वृषभा सुप्रदूर्ति देवानां देवतमाशितिष्ठा विष्णो वरुणा प्रतिहर्यतन्नः इदन्नरा प्रयतमूतये हविः महीनुद्यावा पृथिवी इह ज्येष्ठे रुचा भवता गोषुचयद्भिरर्कैः यत्सीं वरिष्ठे बृहति विमिन्वन् नृवद्भ्यो क्षापप्रधानेभिरेवैः प्रपूर्वये पितरा नव्यसीभिः गीर्भिः कृणोद्भगो सदने ऋतस्य आनोद्यावा पृथिवी दैव्येन जनेन यातं महिमाम्बरूथम् स इत्स्वपा भुवनेश्वासा यदिमे द्यावा पृथिवी जजान उर्वीरभीरे वयसि सुमेके आंशेभिरश्वच्छासमैरदो भूरिन्द्वे चरन्ति चरन्तम् पद्वन्तम् गर्भमपति दधाति नित्यन्न सूनम् पित्रोरुपस्थे तम् पिबृतगोरोदसी सत्यवाचम् इदम् द्यावा पृथिवी सत्यमस्तु पितर्मातर्यदिहोपब्रुवेव भूतम् देवानामपमे अगोभिः विद्यामेषम् वृजनम् जीरदानुम् उर्वी पृथ्वी बहुले दूरे अन्ते उपब्रुवे नमसा यज्ञे अस्मिन् दधाते ये सुभगे सुप्रदूर्ति द्यावा
रक्षतं पृथिवी नो अभ्वात् या जाता ओषधयोति विश्वाः परिष्ठाः या ओषधयः सोमराज्ञीरश्वावतीगो सोमवतीम् ओषधीरिति मातरोऽन्यावो अन्यामवतु शुचिन्नुस्तोमग्नुष्ण्यथद्वृत्रम् उभावामिन्द्राग्नी प्रजर्षनिभ्यः आवृत्रः नागीर्भिर्विप्रः ब्रह्मणस्पते त्वमस्य यन्ता सूक्तस्य बोधितनयम् च जिन्वा विश्वम् तद्भद्रम् यदवन्ति देवाः बृहद्वदेम विदथे सुवीराः स ईनो सत्येभिः सखिभिः शुचद्भिः बोधाय संविधनसैरकर्दतु ब्रह्मणस्पतिर्वृषभिर्वराहैः धर्मस्वेदेभिर्द्रविणम् यानतु ब्रह्मणस्पतेरभवद्यथा वशम् सत्यो मन्युर्महि कर्मा करिष्यतः योगा उदाजत्सदिवे विचाभजतु महीवरीतिश्रवसासपृथगु इन्धानो अग्निम् वनवद्मनुष्यतः कृतब्रह्माशोषुवद्रातः व्ययितु जातेन जातमतिसृत्प्रसृगुंसते यय्ययुजम् कृणुते ब्रह्मणस्पतिः ब्रह्मणस्पते सुयमस्य विश्वः रायस्यामरथ्यो विवस्वतः वीरेषु वीरागुम् उपबृन्धिनस्त्वम् यदीशानो ब्रह्मणावेशि मे हवम् स युज्यनेन स विशासजन्मना स पुत्रैर्वाजम् भरते धनानृभिः देवानायः पितरमाविवासति श्रद्धामनाः विशा ब्रह्मणस्पतिम् यास्ते पूषन्नावो अन्तः शुक्रन्ते अन्यत्पूषे मा आशाः प्रपथे पथामजनिष्टपूषा प्रपथे दिवः प्रपथे पृथिव्याः उभे अभिप्रियतमे सधस्ते आचपराच चरति प्रजानन् पूषा सुबन्धुर्दिव आपृथिव्याः इडस्पतिर्मघवागस्मवर्चाः तम् देवासो अददुः सूर्यायै कामेन कृतम् श्रवसज्जस्वञ्चम् अजाश्वः पशुपावाजवस्त्यः धियम् जिन्वो विश्वे भुवने अर्पितः अष्ट्राम् पूषा शिथिरामुद्वरीवृजतु सञ्चक्षारो भुवना देव ईयते शुचीवो हव्यामरुतः शुचीनाम् शुचिगूहिनाम् यद्धरगो शुचिभ्यः श्रुतेन सत्यमृतसापहायन् शुचिजन्मानः शुचयः पावकाः प्रचित्रमर्कम् गृणते तुराय मारुताय स्वतवसे भरध्वम् ये सहागुंसि सहसा सहन्ते रेजते अग्ने पृथिवीमखेभ्यः अगुंसेष्वामरुतः खादयो मः वक्षस्सु रुक्मा उपशिश्रियाणाः विविद्युतो न वृष्टिभिरुचानाः
अनुस्वधामायुधैर्यक्षमाणाः यावः शर्म शशमानाय सन्ति त्रिधातो निदाशुषे यच्छताधि अस्मभ्यन्तानि मरुतो वियन्ता रयिन्नो धत्तवृषणः सुवीरम् इमे तुरम् मरुतो रामयन्ति इमे सहस्रहस आनमन्ति इमे शकुंसम् मनुष्यतो निपान्ति गुरुद्वेषो अररुषे दधन्ति अरा इवे दचरमा अहेवा प्रजायन्ते अकमामहोभिः कृष्णे पुत्रा उपमासोरभिष्ठाः स्वयामत्या मरुतः सम्मिलिक्षुः अनुतेदायि मह इन्द्रियाय सत्रादे विश्वमनुवृत्रहत्ये अनुक्षत्रमनुसहो यजत्रा इन्द्रदेवेभिरनुते नृषह्ये य इन्द्रशुष्मो मघवन्ते अस्ति शिक्षा सखिभ्यः पुरुहूतनृभ्यः त्वगूहि दृढा मघवन्विचेताः अपावृधि परिवृधिर्नराधः इन्द्रो राजा जगतश्चरुषणीनाम् अधिक्षुमिविषुरूपं यदस्ति ततो ददातु दाशुषे वसूनि चोरद्राध उपस्तुतश्चिदर्वाग् तमुष्टुहियो अभिभूत्योजाः वन्वन्नवादः पुरुहूत इन्द्रः अषाढमुग्रगो सहमानमाभिः गीर्भिर्वर्धवृषभञ्जरुषणीनाम् स्थूरस्य राजो महतो यईशे तमुष्टवामविदधेष्विन्द्रम् यो वायुना जयति गोमतीषु प्रधुष्णुयानयति वस्यो अच्छा आदे सुष्मा वृषभ एतु पश्चात् ओत्तरादधरागा पुरस्तात् आविश्वतो अभिसमेत्वर्वान् इन्द्रद्युम्नगो सुवर्वद्धे यस्मे आदेवो यातु सविता सुरत्नः अन्तरिक्षप्रामहमानो अश्वैः हस्ते दधानो नर्या पुरूणि विवेशयञ्च प्रसुवञ्च भूमा अभिवृषन् कृशैर्विश्वरूपम् हिरण्यशम्यं यजतो बृहन्तम् आस्थात्रभगो सविता चित्रभानुः कृष्णारजागुंसितविषीन्दधानः सखानो देवः सविता समाया आसाविशद्वसुपतिर्वसूनि विश्रयमाणो अमतिमुरुचि मर्तभोजनमधरासतेन विजनाश्रितिपादो अख्यन् रथगो हिरण्यप्रभुगं वहन्तः शश्वद्दिशः सवितुर्दैव्यस्य उपस्थे विश्वा भुवनानि दस्युः विसुपर्णो अन्तरिक्षाण्यख्यतो गभीरवेपासुरः सुनीतः वेदानीको सूर्यः कश्चिकेत कतमान्यागो रश्मिरस्यातताना भगन्धियं वाजयन्तः पुरन्धिम् नराशगुंसोऽग्नास्पतिर्नो अव्यात् आये रामस्य सङ्गथेन येनाम् प्रिया देवस्य सवितुः स्याम
आनो विश्वे अस्त्रागमन्तु देवाः मित्रो अर्यमा वरुणः सजोषाः भुवनो यथा नो विश्वे वृधासः करन् सुषाहादिधुरन्नशवः शन्नो देवा विश्वदेवा भवन्तु शनु सरस्वती सहधीभिरस्तु शमभिषाचः शमुरातिशाचः शन्नो दिव्याः पार्थिवाः शन्नो अप्याः ये सवितुः सत्यसवस्य विश्वे मित्रस्य व्रते वरुणस्य देवाः ते सौभगं वीरवद्गोमदम्नः दधातनद्रविणं चित्रमस्मे अग्ने याहि दूत्यं वारिषेण्यः देवागो अच्छा ब्रह्मकृता गणेन सरस्वतीं मरुतो अश्विनापः यक्षिदेवान् रत्रधेयाय विश्वाणो द्यौः पितः पृथिवीमातरद्धृगो अग्ने भागवसवो मृडतानः विश्व आदित्या अदिते सजोषाः अस्मभ्यगो शर्म बहुलं वियन्त विश्वे देवाः शृणुते मगो हवं मे ये अन्तरिक्षे उपद्यविष्ठा ये अग्निजिह्वाभूतवायजत्राः आसद्यास्मिन् बर्हिषि मादयध्वम् आवामित्रावरुणा हव्यजुष्टिम् नमसा देवा वमसा ववृत्याम् अस्माकं ब्रह्मकृतनासु सह्या अस्माकं दृष्टिर्दिव्यासु पारा युगं वस्त्राणि पीवसा वसाथे युगोरच्छिद्रामन्तवो हसर्गाः अपागिरतमृतानि विश्वा ऋतेन मित्रावरुणा सजेथे तत्सुवां मित्रावरुणा महित्वम् ईर्वाकस्थुषीरहभिर्दुदुह्रे विश्वाः पिन्वधस्वसुरस्य धेनाः अनुगामेकः परिरामवर्ती यद्वदोहिष्ठन्नातिविदे सुदानो अच्छिद्रगो शर्म भुवनस्य गोपा ततो मित्रावरुणापवीष्टम् शिशासन्तो जीभिवागुंसस्याम आनो मित्रावरुणा हव्यदातिम् घृतैर्गव्योगिमुक्षतमिडाभिः प्रतिभामत्रवधमाजनाय प्रणीतमुद्रो दिव्यस्य चारो प्रभाहवासि श्रुतं जीवसेनः आनो गव्योतिमुक्षतं घृतेन आनो जने श्रवयतं युवाना श्रुतं मे मित्रावरुणा हवेम इमा रुद्राय स्थिरधन्वने गिरः क्षिप्रेशवे देवाय स्वधाम्ने अषाढाय सहमानाय मीढुषे तिग्मायुधाय भरता शृणोतना त्वादत्तेभिरुद्रशन्तमेभिः शतगोहिमा अशीयभेषजेभिः यस्मद्वेषो वितरं यगूहः यमीवागुश्चादयस्वाविशूचिः अर्हन् बिभर्षिमानस्तोके आते पितर्मरुतागुंसुं नमेतु मानः सूर्यस्य सन्दृशो युयोधाः अभिनो वीरो अर्वतिक्षमेत प्रजा ये महिरुद्र प्रजाभिः ये वा बभ्रो वृषभजे गिताना
यथा देवनहृणीशेन हगुंसि हावनश्रूर्नो रुद्रेह बोधि बृहद्वदेव विदथे सुवीराः परिणो रुद्रस्य हेतिस्तु हि श्रुतम् मीढुष्टमारुहन् बिभर्षि त्वमग्ने रुद्र आवो राजानम् सूर्यो देवी मुषसकुरोचमानामर्यः नयोषामभ्येति पश्चात् यत्र नरो देवयन्तो युगानि वितन्वते प्रतिभद्राय भद्रम् भद्रा अश्वा हरितः सूर्यस्य चित्रा एतग्वा अनुवाद्यासः नमस्यन्तो दिव आपृष्ठमस्तु परिद्यावा पृथिवी यन्ति सद्यः त्वत्सूर्यस्य देवत्वं तन्महित्वम् मध्यागर्तोर्विदधगो सञ्जभार यदेदयुक्तहरितः सधस्थाद् आद्राद्रीवासस्तनुते सिमस्मै तन्मित्रस्य वरुणस्याभिचक्षे सूर्यो रूपं कृणुते द्योरुपस्थे अनन्तमन्यदृषदस्य पाजः कृष्णमन्यद्धरितः सम्भरन्ति अद्या देवा उदिता सूर्यस्य निरगुंहसः पिबृतानिनमिरमद्यात् तन्नो मित्रो वरुणो मामहन्ताम् अदितिः सिन्धुः पृथिवी उदद्यौः दिवो रुक्म उरुचक्षा उदेति दूरे अर्थस्तरनिर्भ्राजमानः नूनञ्जनाः सूर्येण प्रसूताः आयन्नर्थानि कृणवन्नपागुंसि शन्नो भवचक्षसा शन्नो अह्ना शम्भानुनाशगो हिमाशं घृणेन यथा शमस्मै शमसद्दुरोणे तत्सूर्यद्रविणन्धेहि चित्रम् चित्रम् देवानामुदगादनीकम् चक्षुर्मित्रस्य वरुणस्याग्नेः आप्राद्या वा पृथिवी अन्तरिक्षम् सूर्य आत्मा जगतस्तस्थुषश्च त्वष्टा दधत्मन्नस्तुरीपम् त्वष्टा वीरम् विशङ्गरूपः दशेमन्वष्टुर्जनयन्तगर्भम् अतन्द्रासो युवतयो बिभर्तम् तिग्मानीकद्वस्वयस सञ्जनेषु विरोचमानम् परिशीर्णयन्ति आविश्यो वर्धते चारुरासु जिह्वानामूर्ध्वस्वयसा भुपस्थे उभे त्वष्टुर्बिभ्यतुर्जायमानात् प्रतीक्षीस्गुहम् प्रतिजोषयेते मित्रो जनान् प्रसमित्रा अयम् मित्रो नमस्य सुषेवः राजा सुक्षत्रो अजनिष्ठवेधाः तस्य वयगो सुमतौ यज्ञियस्य अपि भद्रे सौमनसे स्याम अनमीवास इव यामदन्तः मितज्मभो परिमन्ना पृथिव्याः आदित्यस्य व्रतमुपक्ष्यन्तः वयम् मित्रस्य सुमतौ स्याम मित्रन्न ईगुंशिव्यागोषु गव्यवतो स्वाधियो विदधे अस्मती जनन् अरेजयता रोदसी पाजसा गिरा प्रतिप्रियं यजतं जनुषामवः महागुं आदित्योमसोपसद्यः यातयज्जनो गृह्णते सुषेवः तस्मादेतत्पुण्यतमायजुष्टम्
अग्नौ मित्राय हविराजुहोता आवागोरथो रोदसी बद्वधानः हिरण्यजो वृषभिर्यात्वश्वैः घृतवर्धनिः पदिभिरुचानः ईशां वोढारुपतिर्वाजिनीवान् सपप्रधानो अभिपञ्चभूम त्रिबन्धुरो मघसायातु युक्तः विशो येन गच्छतो देवयन्तीः कुत्रचिद्याममश्विना दधाना दस्रा यशसा यातमर्वाक् दस्रामितिम् मधुमन्दम् विराधः विवागो रथो मध्वा यादमानः आतान् दिवो बाधते वर्धलिभ्याम् युवो श्रियम् परियोषा वृणीता सूरो दुहिता परितक्रियायाम् यद्देवयन्तमवधश्यतीभिः परिघ्रको सभाम् मनभाम् वयोगाम् यो हस्य वागोरथिरावस्त उस्राः रथो युजानः परियाति वर्तिः तेन नश्ययो रुषसा व्युष्टौ न्यश्विनामहतयज्ञे अस्मिन् युवम् भुज्युमविद्धगो समुद्रे उदूहधुरर्नसो अस्रिधानैः पतस्त्रिभिरश्रमैरव्यधिभिः गोसराभिरश्विना पारयन्ता अग्निशोमायो अद्यवाम् इदम् रजः पर्यति तस्मै दत्तगो सुवीर्यम् गवाम्बोषग्रस्वश्रियम् यो अग्निशोमा हविषास पर्यात् देवद्रीचामनसायो हृदेन तस्य प्रजगो रक्षतम् पातमगुहसः विषेजनाय महि शर्म यच्छतम् अग्निशोमाय आहुतिम् यो वान्दाशाद्धविष्कृतिम् स प्रजया सुवीर्यम् विश्वमायुर्व्यश्नवतु अग्निशोमा चेति तद्वीर्यम् वा यदमुष्णीतमहसम् फणिङ्गो अवादिरतम् प्रथयस्य शेषः अविन्दतज्योतिरेकम् बहुभ्यः अग्निशोमा विमगुंसुमेऽग्निशोमा हविषः प्रस्थितस्य कान्ताय कल्याणनिधये निधयेऽर्थिनाम् श्रीवेङ्कटनिवासाय श्रीनिवासाय